श्री प्रदोष पूजा महिम वर्णनम ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलये प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरैर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सव सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलैरमन्दविलसद्गन्धैर्मनन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः
रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत्। पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्यसमं खलु व्रतमिदं त्यागेश्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारणनियमाचारैः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथनाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्ये मुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा
तन्नाशकैस्तैर्विना ब्रह्मांड प्रलये प्रदोष समये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्कर परः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तान समृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सव सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मनन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः शान्ममतस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरेः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवेः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्यसमं खलु व्रतमिदं त्यागेष्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायङ्काल शिवार्चनेन भगवान्
तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमाचारः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथनाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयः प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हरशङ्कर स्मरहर त्राहित्यमन्दोत्सव सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मनन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत्
साहस्य सायं मुहुः वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमाम् रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनम् सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरेः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनैरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणास्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्यसमं खलु व्रतमिदं त्यागेश्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारणनियमाचारैः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोष समये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा देवास्तावदुमा सहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यैः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणीगणनाथनाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम्
यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलये प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हरशङ्कर स्मरहर त्राहीत्यमन्दोत्सव सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मनन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहो साहस्य सायं मुहुः वासः शान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरेः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायङ्कालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवेः लोके शाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलं सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत्
पातिव्रत्य समं खलु व्रतमिदं त्यागेष्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनं सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारनियमाचारः स तुष्यत्यपि तस्मात् सायमुमासहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्ति तानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमये स्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर् बिल्वाद्यः कुसुमैश्च चन्दनवरैः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्ति वामृतास्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्राह्मण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुर्वीर्यपातोद्भवम् पापिष्ठातिवरिष्ठमयपकुलस्त्रीयोनिगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्डप्रलयः प्रदोषसमये यः शङ्करानर्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी सुनकजा जातापि सारासभे ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृते सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविभवा द्यभ्युच्चयः सन्ततम् तत्पादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हरशङ्करस्मरहर त्राहीत्यमन्दोत्सव सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मनन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दिनयापनं भवतु मे यः सायमीशार्चनं
ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादरास्वादनं व्यासक्ता शिवलिङ्गपूजनमहोत् साहस्य सायं मुहुः वासः शान्ममतस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चनं सायं सन्ततमेव शान्तहृदयाः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरेः पुष्पैरमन्दैरपि प्राज्याज्यान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भीपाकमुपेत्य गर्भजनितं क्लेशं च सम्प्राप्यते संसारार्णवमञ्जनेरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमसकृत तत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवहा धारः सुराराधितः तत्पादाम्बुजपूजनेन भगवान् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहोरात्रं च यो नीयताम् किं तैः सायमुमा सहाय चरणाम्भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेष्य किं दुर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकालशिवार्चनेन भगवान् तुष्टो यथा शङ्करः तदवन्नान्यविशेषकारणनियमाचारैः स तुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि